श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भावग्राह्य क्लेशहारिन् सुकेते घोरात्कष्टादुदरास्मान्नमस्ते त्वं नो माता त्वं पिताब्तोऽधिपस्त्वं त्राता योगक्षेमकृत् सद्गुरुस्त्वम् त्वं सर्वस्व नो प्रभो विश्वमूर्ते घोराकष्टादुद्धरास्मा नमस्ते पापं तापं याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदन्यं त्रातारं नो वीशईशास्य चूते त्कष्टादुद्धरास्मा नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता पूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टादुद्धरास्मा नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिम् सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टा दुद्धरास्मा नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेऽन्यतो भक्त्या स श्रीदत्तप्रियो भवे